हरिओम सर्वेभ्यो नमो नमः। आज आप श्री माघ कवि प्रणीत शिशुपाल बधम प्रथम सर्ग का आप वाचन श्रवण करेंगे। अथ कविकुल कमल दिवाकरो माघ काव्यम यशसे अर्थकृते व्यवहार विदे शिवेतरछतये इत्यादि युक्ति प्रामाण्यात् काव्यस्य च अनेक श्रेयः साधनत्वात् शिशुपालवधाख्यम महाकाव्यम चिकीर्षु ग्रंथ परिसमाप्ति प्रतिबंधक अनेक विघ्न दुरिताधि व्याधि प्रशमनार्थम आदौ श्री शब्द प्रयोग पुरस्सरम भगवतः श्रीकृष्णस्य श्री नारद दर्शन रूप वस्तु निर्देशात्मकं मंगलम आचरण काव्य कथाम आरभते। श्रियः पतिः श्रीमती शासितुं जगन्निवासो वसुदेव सद्मनि वसन्तदर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्कभुवं मुनिं हरि हिरण्यगर्भाङ्कभुवं मुनिं हरिः गतं तिरश्चीनमनुरुसारथे प्रसीद्धमूर्ध्वज्वलनं हविर्भुजः पतत्यधोधाम विशारि शर्वतः किमेतदित्याकुलिमेक्षितं जनैः किमेतदित्याकुलिमेक्षितं जनैः चयस्त्विषामेत्यवधारितं पुरा ततः शरीरीति विभाविता कृतिं विभुर्विभक्तावयवं पुमान्निति क्रमादमुं नारदयित्यबोधिशः क्रमादमुं नारदयित्यबोधिशः नमान्नधोधो बृहतः पयोधरान् समूढकर्पूरपरागपाण्डुरं क्षणं क्षणोच्छेप्तगजेन्द्रकृत्तिना स्फुटोपमं भूतिसितेन शम्भुना दधानमम्भोरुहकेसरद्युतिः जटाः शरच्चन्द्रमरीचिरोचिषं विपाकपिङ्गास्तुहिनस्थलीरुहो धराधरेन्द्रं व्रतति ततीरिव धराधरेन्द्रं व्रतति ततीरिव पिसङ्गमञ्जीयुजमर्जुनच्छविं वशानमीळाजिनमज्जनद्युतिः सुवर्णसूत्राकलिताधराम्बरां विडम्बयन्तं सितिवाससस्तनुं विडम्बयन्तं सितिवाससस्तनुं विहङ्गराजाङ्गरुहैवायतैः हिरण्मयूर्वीरुहवल्लितन्तुभे कृतोपवीतं हिमशुभ्रमुच्चकैः घनं घनान्ते तडिताङ्गलैरिव घनं घनान्ते तडिताङ्गलैरिव निसर्गचित्रोज्ज्वलसूक्ष्मपक्ष्मणा लसद्विसच्छेदसिताङ्गसङ्गिनां चकासतं चारुचमूरुचर्मणा कुथेन नागेन्द्रमिमेन्द्रवाहनम् कुथेन नागेन्द्रमिमेन्द्रवाहनम् अजस्रमास्फालितवल्लकीगुणच्छतोज्ज्वलाङ्गोष्ठनखांसुभिन्नया पुरः प्रवालैः इव पूरितार्घया विभान्तमक्षस्फटिकाक्षमालया विभान्तमक्षस्फटिकाक्षमालया रणद्भिराघट्टनया नभस्वतः पृथक् विभिन्नश्रुतिमण्डलैः स्वरैः स्फुटीभवद्ग्रामविशेषमूर्च्छनाम् अवेक्ष्यमाणं महतिं मुहुर्मुहुः अवेक्ष्यमाणं महतिः अवेक्ष्यमाणं महतिं मुहुर्मुहुः निवर्त्य सोऽनुव्रजतः कृतानति अतीन्द्रियज्ञाननिधे नभः श्रदः निवर्त्य सोऽनुव्रजतः कृतानतिन् अतीन्द्रियज्ञाननिधे नभः श्रदः
सभासदस्यादितदैत्यसम्पदः पदं महेन्द्रालयचारुचक्रिणः पदं महेन्द्रालयचारुचक्रिणः पतत् पतत्पतङ्गप्रतिमस्तपोनिधिः पुरोष्ययामन्न भुवि व्यलीयत गिरेस्तडित्वान्निवतावदुच्चकैः जवेन पीठाद् उदतिष्ठदच्युतः अथ प्रयत्नोन्नमितान्नमत्फणैः धृते कथञ्चित् फणिनां गणैरथः न्यधायिसातामभिदेवकीसुतं सुतेन धातुश्चरणौ भुवस्थले तमर्घमर्घादिकया विपुरुषः ससर्पयाथाधुसपर्यपुपुजत् गृहानुपैतुं प्रणयाद् अभीप्सो भवन्ति न पुण्यकृतां मनीषिणः न यावदेतावुदपश्यदुत्थितौ जनस्तु साराञ्जनपर्वताविव स्वहस्तदत्ते मुनिमासने मुनिश्चिरन्तनस्तावदन्यविविशत् महानीलशिलारुचः पुरो निषेदिमान् कंसकृशः सविष्टरे स्फुर्तोदयार्द्रेरभिषायमुच्चकैः अचोचुरच्चन्द्रमसोऽभिरामताम् विधाय तस्यापचितिं प्रसेदुषः प्रकाममप्रीयतयज्वनं प्रियं विधाय तस्यापचितिं प्रसेदुषः प्रकाममप्रीयतयज्वनं प्रियः गृहीतुमार्यान् परिचर्यया मुहुः महानुभावाहि नितान्तमर्थिनः अशेषतीर्थो बहिर्ता कमण्डलोः निधाय पाणौ ऋषिणाभ्युदीरिता अघौघविध्वंसविधौ पटीयसिः न तेन मूर्ध्ना हरिरगृहीदपः सकाञ्चने यत्र मुनेः अनुज्ञया नवाम्बुतस्यां तनोर्न्यवीक्षत जिगाय जम्बूजनितश्रियः श्रियं सुमेरुशृङ्गस्य तदाशनं सुमेरुशृङ्गस्य तदाशनम् सततकार्त्रस्वरभास्वराम्बरः कठोरतारादिपलाञ्छनच्छविः विद्युतेवाडवजातवेदसः शिखाभिराश्लेष्ट इवाम्भसां निधेः रथाङ्गपाणेः पटलेन रोचिषा मृषे द्विषस्वं बलिता विरेजिरे चलत्फलासान्तरगोचरास्तरोस्तु सारमूर्तिरिव नक्तमंसवः प्रफुल्लतापीच्छनिभैरभिसुभिः शुभैश्च सप्तच्छदपांशुपाण्डुभिः परस्परेण छुरितामलक्षभिः तदैकवर्णौ युवतौ बभूवतुः युगान्तकालप्रतिसंहृतात्मनो जगन्ति यस्यां सविकाशमाशद
जगन्ति यस्यां सविकासमाशत तनौ ममुस्तत्र न कैटभद्विषस्तपोधनाभ्यागमसम्भवा मुदः निदाघ निदाघयामानमिवाधिदिधितिं मुदा विकासं मुनिमभ्युपेयुषि विलोचने बिभ्रदधिश्रुतसृणि सपुण्डरीकाक्ष इति स्फुटोऽभवत् सितं सितिम्ना सुतरां मुने वपु विसारिभिः सौधमिवाथलं भयन् द्विजा बलिव्या जनिशाङ्कराशुभे शुचे स्मितावाचमो दच्युतः शुचे स्मितावाचमवोच्यदच्युतः हरत्यघं सम्प्रति हेतुरेष्यतः शुभस्य पूर्वाचरितैः कृतं शुभैः शरीरभाजां भवदीयदर्शनं व्यनक्तिकालत्रितयेऽपि योग्यताम् जगत्यपर्याप्तसहस्रभानुना न भिन्नयन्तु नयन् जगत्यपर्याप्तसहस्रभानुना नयन्नियन्तुं समभाविभानुना प्रसह्यतेजोभियसङ्ख्यतागतम् असङ्ख्यताङ्गतैः रदस्त्वयानमनोत्तमं तमः अनुत्तमम् अधः तमः असङ्ख्यतां गतैः तेजोभिः प्रसह्य त्वया अनुत्तमम् कृतः प्रजाक्षेम कृता प्रजासृजा सुपात्रनिक्षेपनिराकुलात्मना सदोपयोगेऽपि गुरस्तमक्षयो निधिः श्रुतीनां धनसम्पदामिव विलोकनेनैव तवामुना मुने नैव तवामुना मुने कृतः कृतार्थोऽस्मि निवर्हितां महसा तथापि शुश्रूषुवहं गरीयसी गिरोऽथवा श्रेयसि केन तृप्यते ये बहुत ही इम्पोर्टेंट सूक्ति है। गिरोऽथवा श्रेयसि केन तृप्यते। 30 नंबर का श्लोक देखेंगे। गतस्पृहोऽप्यागमनं प्रयोजनं वदेति वक्तुं व्यवसीयते यया तनोति नस्तामुदितात्मगौरवो गुरोस्तवैवागमयेव धृष्टताम् इति ब्रुवन्तं तमुवाच सभ्रती न वाच्यमित्थं पुरुषोत्तमं त्वया तमेव साक्षात्करणीय इत्यतः किमस्ति कार्यं गुरुयोगिनामपि उदेर्णरागः प्रतिरोधकं जनैरभीक्षणमक्षुण्णयतयाति दुर्गमम् उपेयुषो मोक्षपथं मनस्विनः तमग्रभूमिः निरपाय संश्रया उदासितारं निगृहीतमानसैः गृहीतमध्यात्मदृशा कथञ्चन बहिः विकारं प्रकृतेः पृथग्विदुः पुरातनं त्वां पुरुषं पुराविदः निवेशयामासिथ हेलयोद्धृतं फणाभृतां छादनमेकमोकषः जगत्त्रयैकस्थपतिस्त्वमुच्चैः
अहीश्वरस्तम्भशिरःशुभूतलम् अनन्यगुर्वास्तव केन केवलः पुराणमूर्तेः महिमावगम्यते। मनुष्यजन्मापि सुरासुरान् गुणैः भवान् भवच्छेदकरैः करोत्यधः। अब द्वितीय भाग में जो है आगे का श्लोक पूर्ण किया जाएगा। प्रथम भाग में 35 श्लोक तक का आप वाचन श्रवण करेंगे। ओम हरिओम तत्सत।